ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्युमुक्षीयमामृतात्। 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 सबको मेरा रिक्वेस्ट है, जो मंत्र है इसको बार बार शेयर करो ताकि भगवान शिव जी का कल बहुत अच्छा दिन है, सबको ये मंत्र सुनने को मिले और सब मंत्र को सुन एक दिया जला के रात को सब सुनते रहे, इसमें बहुत फायदा मिलेगा। कल भोलेनाथ के दिन है, महाशिवरात्रि है, इस मंत्र को बार बार सुनो और सबको शेयर करो ताकि लोगों के पास ये मंत्र पहुंच सके। अगर मेरे मंत्र में शक्ति है, मंत्र सुन के आपको अच्छा लग रहा है तो आप SS लिखते चलो। ମନ୍ତ୍ର ଶୁଣିଲା ପରେ ଯେ ଆପଣ ରୋଗ ଦୁଃଖ କଷ୍ଟ ଦୂର ହେଉଛି, ଭଲ ଲାଗୁଛି, ଆପଣ SS ଲେଖନ୍ତୁ। ସମସ୍ତେ ଦେଖନ୍ତୁ ଯେ ମନ୍ତ୍ରରେ କେତେ ଶକ୍ତି ଅଛି। ମନ୍ତ୍ର ଶୁଣିବ ଯେ ତା ରୋଗ ଦେହ ଦୁଃଖ କଷ୍ଟ ଦୂର ହେଇଯିବ। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। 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 ओम तत्पुरुष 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 विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ସମସ୍ତଙ୍କୁ ଅନୁରୋଧ, କାଲି ଶିବରାତ୍ରିରେ ସନ୍ଧ୍ୟାରେ ଗୋଟେ ଦୀପ ଜଳାଇବେ ଆଉ ଓಂ ନମଃ ଶିବାୟ ଜପ କରନ୍ତୁ। ଯଦି ବି କିଛି ନାହିଁ, ଏ ମନ୍ତ୍ରକୁ ବାରମ୍ବାର ଶୁଣନ୍ତୁ। ମନ୍ତ୍ର ବହୁତ ପାୱାରଫୁଲ୍। ଆମର ମନସ୍କାମନା ଯଦି ପୂର୍ଣ୍ଣ କରେ, ସେ ମନ୍ତ୍ରକୁ ବାରମ୍ବାର ଶୁଣନ୍ତୁ, ଦୀପ ଜଳାନ୍ତୁ, ମନ୍ତ୍ର ଶୁଣନ୍ତୁ। ଏ ମନ୍ତ୍ରରେ ବହୁତ ଶକ୍ତି ଅଛି, ନିଜେ ଅନୁଭବ କରିପାରିବେ। ସମସ୍ତେ ଛୋଟ ଅନୁରୋଧ, ଏ ଭିଡ଼ିଓଟା ବାରମ୍ବାର ସେୟାର କରନ୍ତୁ, ଲୋକମାନଙ୍କ ପାଖରେ ମନ୍ତ୍ର ପହଞ୍ଚି ପାରିବ। ଏ ମନ୍ତ୍ର ଯିଏ ଶୁଣିବ, ତା ରୋଗ ଦୁଃଖ କଷ୍ଟ ଦୂର ହେଇଯିବ। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं।